ईपीजी पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। अहं सतीशः केएस श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वेदांत विभागे अद्वैत वेदांतं पाठयामि। अस्माभिः पूर्वस्मिन् पाठे सांख्यदर्शन विषये चर्चा कृता। अद्यतने पाठे योगदर्शनम् अवलम्ब्य काचन चर्चा विधीयते। वस्तुतः सांख्यशास्त्रं योगशास्त्रं च परस्परपूरकम्। अतएव एकशास्त्रत्वेन अनयोः शास्त्रयोः व्यपदेशः भवति। अतः सांख्यदर्शनं विचिन्त्य तद्विषये विचारं कृत्वा पुनः योगदर्शने जिज्ञासा कर्तव्या इति प्रसंग एव संगतिः भवति। तत्र आदौ वयं को नाम योगः इत्येव आरभ्य विचारं कुर्मः। चित्तवृत्तीनां निरोध एव योगः। योगश्चित्तवृत्तिनिरोधः इति योगसूत्रम्। को नाम निरोधः? निरोधो नाम स्वकारणे लयः। चित्तं नाम किम्? चित्तवृत्तीनां निरोधः इत्यत्र चित्तम् इति शब्दः भवति। चित्तं नाम महत्तत्वं, बुद्धिरेव। मनः, अहङ्कारः, बुद्धिः, अन्तःकरणम् इत्येतत् सर्वं चित्तमित्यस्यैव नामान्तराणि भवन्ति। योगशास्त्रे चित्तपदेन उक्तम् अन्तःकरणं बुद्धिमुपलक्षयति। इत्युक्तौ अत्र यावतीनां बुद्धिवृत्तीनां सात्विकानां वा राजसीनां वा तामसीनां वा भवतु प्रमाण विपर्यय विकल्प निद्रा स्मृत्यभिधानानाम् एतासां वृत्तीनां स्वकारणे बुद्धितत्वे लयः, आत्यन्तिको लयः योगः इत्युच्यते। स च लयः द्विविधः। आद्यः ध्यातृ ध्यान ध्येय इति त्रिपुटी सूक्ष्मास्तित्वरूपः, द्वितीयस्तु त्रिपुट्याः पूर्ण विलयस्वरूपः। अतः चित्तवृत्तिनिरोधात्मकः द्विविधः योगः अयं सम्प्रज्ञातः असम्प्रज्ञातश्च इति। चित्तस्य भूमयः भवन्ति योगो नाम समाधिः। स च समाधिः सार्वभौमः चित्तस्य धर्मः। क्षिप्तं मूढं विक्षिप्तं एकाग्रं निरुद्धम् इति चित्तस्य भूमयः समाम्नाताः सन्ति। तासु भूमिषु क्षिप्तं नाम किम् इत्युक्तौ रजोगुणस्य समुद्रेकात् तत्तद्विषयेषु क्षिप्यमाणम् अत्यन्तमस्थिरं सतत प्रवृत्तिवत् चित्तं क्षिप्तं भवति। तमोगुणस्य समुद्रेकात् तत्तद्विषयेभ्यः परावृत्तं सत् आलस्य निद्रा वृत्तिमत् गुरुचित्तं मूढं भवति। विक्षिप्तं च सत्वगुणस्य समुद्रेकात् रजसा अनुविद्धत्वात् प्रायशः अस्थिरं कदाचित् तु स्थिरं भवति। एकाग्रं रजस्तमो वृत्तिभिभवे सत्वस्य अतीव समुद्रेके सति सत्वमात्रवृत्तिकम् अत्यन्त स्थिरम् एकतानं चित्तं। निरुद्धं सत्वरजस्तमोमयीनां यावतीनां वृत्तीनां स्वकारणे बुद्धौ अत्यन्तलयः इति। तादृशं चित्तं केवलबुद्धिः इति ख्यायते। सा च अतीव स्थिरतमा। एकाग्रे चेतसि सम्प्रज्ञातः योगः भवति, निरुद्धे चेतसि च असम्प्रज्ञातः योगः लभ्यते। क्षिप्त मूढ विक्षिप्त भूमिषु योगः न सम्भवति। चित्तवृत्तिनिरोधे सति द्रष्टुः पुरुषस्य स्वरूपे स्थितिर्भवति। स्वरूपावस्था भावे पुरुषः वृत्तीनां स्वरूपतां धारयति। इयमेव बन्धदशा पुरुषस्य प्रकृत्या सह अनादिसम्बन्धः। बीजाङ्कुरवत् अयं भवति। इत्युक्तौ अविद्यया पुरुषः वृत्तिभिः सङ्गच्छते। वृत्तयः चित्तस्य परिणामविशेषाः भवन्ति। व्यवस्थिते धर्मिणि धर्मान्तरतिरोभावेन धर्मान्तरप्रादुर्भावः परिणामः कथ्यते। चित्तं तु सत्त्वमेव। सत्त्वप्रधान गुणपरिणामत्वात् सत्त्वं तदेव भवति। तदेव सत्त्वस्वरूपं चित्तं त्रिगुणभेदात् अनन्तवृत्तियुतं भवति। चित्तवृत्तीनाम् अनन्त्येपि सर्वाः ताः क्लिष्टाः अक्लिष्टाः पञ्चावयवेषु विभक्ताः सन्ति। पञ्चतयः वृत्तयः सन्ति। इत्युक्तौ प्रमाण विपर्यय विकल्प निद्रा स्मृतयः इति पञ्चतयः वृत्तयः भवन्ति। तासु यथार्थज्ञानं प्रमा तत्करणं प्रमाणं कथ्यते। अर्थात् यथार्थज्ञानसिद्धि साधनरूपं प्रमाणशब्दवाच्यं। तच्च प्रत्यक्ष अनुमान आगमरूपेण त्रिविधम्। द्वितीया वृत्तिः विपर्ययः भवति। मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् इति। अतथाभूते अर्थे
तथा उत्पद्यमानं ज्ञानं विपर्ययः वृत्तिः भवति। यथा शुक्तिकायां रजतभ्रान्तिः। तृतीयः वृत्तेः विधः भवति विकल्पः। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति। अर्थात् वस्तुनः तथात्वम् अनपेक्षमाणः यः अध्यवसायः सः विकल्पः इत्युच्यते। यथा पुरुषस्य चैतन्यम् इति। वस्तुतः चैतन्यमेव पुरुषोऽस्ति, तथापि पुरुषस्य चैतन्यम् इति विभज्य व्यवहरामः। चतुर्थः विधः अभावप्रत्यालम्बनावृत्तिः निद्रा। अर्थात् या तमसः सततम् उद्रिक्तत्वात् समस्त विषय परित्यागेन प्रवर्तते सा वृत्तिः निद्रा भवति। अनुभूत विषय असंप्रमोषः स्मृतिः। प्रमाणेन अनुभूतस्य विषयस्य यः असंप्रमोषः संस्कारद्वारेण बुद्धौ उपारोहः सा स्मृतिः कथ्यते। उक्ताः प्रमाण विपर्ययादयः सकलाः वृत्तयः सुख दुःख मोहकरत्वात् क्लेशान्तर्गता एव भवन्ति। अतः स्वरूप प्रतिष्ठावाप्तये तन्निरोधः आवश्यकः इति ध्यातव्यम्। अतः वृत्तिनिरोधः आवश्यकः, अतएव वृत्तिनिरोधोपायाः इदानीं सम्प्रति विचारणीयाः। एते च उपायाः अधिकारिभेदात् भिन्नाः भवन्ति। कः नाम अधिकारी? अधिकारी उत्तम मध्यम अधम भेदात् त्रिविधः सः अधिकारी भवति। वस्तुतस्तु किं भवति? अभ्यास वैराग्याभ्यां वृत्तिनिरोधः भवति। अयम् उत्तमाधिकारिणां कृते निर्दिष्टः उपायः, यः अभ्यास वैराग्याभ्यां वृत्तिनिरोधः। तत्र को नाम अभ्यासः इत्युक्तौ तत्र स्थितौ यत्नः अभ्यासः इत्युच्यते। वैराग्यञ्च दृष्ट आनुश्रविक विषय वितृष्णस्य वशीकारसंज्ञकं वैराग्यम् इति उच्यते। क्रियायोगेन वृत्तिनिरोधः अयं च मध्यमाधिकारिणां कृते निर्दिष्टः। कः क्रियायोगः? तपस्वाध्याय ईश्वर प्रणिधानानि क्रियायोगः। तत्र तपो नाम रजस्तमः समुद्रेकात् जायमान अशुद्धि संभेदकं। स्वाध्यायो नाम प्रणवादि पवित्र मंत्राणां जपः मोक्षशास्त्र अध्ययनं वा। एवमेव ईश्वर प्रणिधानं नाम सर्वक्रियाणां परमगुरौ ईश्वरे अर्पणं तत्फल संन्यासो वा। तत्फलं क्लेश तनुकरणं समाधि भावनञ्च। इत्युक्तौ समाधि भावनार्थः क्लेश तनुकरणार्थश्च। अष्टाङ्गैः वृत्तिनिरोधः मन्दाधिकारिणां कृते निर्दिष्टः। अष्टाङ्गाः भवन्ति यम नियमादयः। तत्र यमाः भवन्ति अहिंसा, सत्यम्, अस्तेयं, ब्रह्मचर्यम्, अपरिग्रहश्च। नियमः भवति शौचः, सन्तोषः, तपः, स्वाध्यायः, ईश्वरप्रणिधानं चेति। आसनं भवति स्थिरसुखमासनं। प्राणायामः तस्मिन् सति श्वासप्रश्वासयोः गतिविच्छेदः इत्युच्यते। प्रत्याहारः स्वविषय असंप्रयोगे इन्द्रियाणां चित्स्वरूपानुकरणम् एव भवति। धारणा चित्तस्य देशबन्धः। ध्यानं तत्र प्रत्येकतानता ध्यानं। समाधिः तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव। फलं च वैराग्य क्रियाफलाश्रयत्व, सर्वरत्नोपस्थान, वीर्यलाभ, सुखलाभ, अशुद्धिक्षय, आत्मसंबोध, इष्टदेवता संप्रयोग, समाधिनाम् उपलब्धिर्भवति। एवञ्च संयमात् सिद्धयः जायन्ते। तत्र आदौ प्रथमः यः चित्तवृत्तिनिरोधोपायः अस्माभिः उक्तः तद्विषये किञ्चित् विचारयामः। चित्तवृत्तीनां निरोधः योगः इत्याख्यायते। दुःखात्मकत्वात् उक्ताः प्रमाणादि सर्वाः वृत्तयः निरोद्धव्याः। तदपि उक्तमेव। आसां निरोधे संप्रज्ञातो वा असंप्रज्ञातो वा समाधिर्भवति। तत्र जिज्ञासा जायते यत् आसां निरोधे उपायः कः? तदा सूत्रेण उत्तरम् उक्तम्। इदमपि अस्माभिः पूर्वं संक्षेपतः उक्तमेव। अभ्यासवैराग्याभ्यां तन्निरोधः। चित्तवृत्तीनां निरोधाय अभ्यासवैराग्ययोः समुच्चयः उपायत्वेन अपेक्षितः अनिवार्यश्च। स्पष्टीकृतं यत् चित्तरूपिणी नदी उभयतो वाहिनी अस्ति। सा कदाचित् विवेक विषयमार्गगामिनी कल्याणावहा अपि भवति, कदाचित् संसाराभिमुखी अविवेक विषयमार्गगामिनी पापावहा अपि भवति। अतः वैराग्येन विषयस्रोतः खिलीक्रियते, अर्थात् अल्पीक्रियते। एवञ्च विवेकदर्शनस्य अभ्यासेन विवेकस्रोतः बलवत् क्रियते इति उभयाधीनः चित्तवृत्तिनिरोधः। यथा पक्षी पक्षद्वय सद्भावेन उड्डयन प्रभवः भवति, तथैव साधकः योगी
अभ्यास वैराग्याभ्याम एव चित्तवृत्ति निरोधन प्रभवः सन् मोक्षमार्गे अग्रे सरति। तदुक्तं गीतायामपि असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते इति। तत्र अभ्यासो नाम तत्र स्थितौ यत्नः अभ्यासः। इदम् अस्माभिः पूर्वमेव उक्तम्। राजस तामस वृत्ति रहितस्य चित्तस्य या सात्विक वृत्ति वाहिता विमलता भवति सा एकाग्रता कथ्यते। सा एव एकाग्रता सूत्रे स्थितिपदेन निर्दिष्टा। अस्याम् एकाग्रता रूप स्थितौ कृतः प्रयासः उत्साहो वा अभ्यासः उच्यते। चित्तस्थैर्यमेव तस्य फलं भवति। तच्च साधककृत यमादि साधनानुष्ठितम्। इदमत्र ध्येयं यत् साधनगोचरः कर्तृव्यापारः फलगोचरो न भवति। अतः साधकस्य यत्नेन अनुष्ठितानि यमादि साधनानि न हि स्वयं फलरूपाणि अपितु चित्तस्थैर्यरूप फलं प्रति साधनभूतानि भवन्ति। सूत्रस्थं स्थितौ इति पदम् अभ्यासस्य प्रयोजनपरम् एवञ्च यत्नः इति पदम् अभ्यासलक्षणपरकमस्ति। स च अभ्यासः दीर्घकालसेवितः निरन्तरसेवितः एवञ्च सत्कारसेवितश्च भूयात्। अन्यथा स दृढभूमिः न स्यात्। एवञ्च विशेषणत्रयसम्पन्नः सन्दृढावस्थः न सहसा भवति। अभ्यासः वित्थानसंस्कारैः अनिर्भूतविषये भवति। तत्र सूत्रप्रमाणं स तु दीर्घकाल आदर नैरन्तर्य सत्कारासेवितो दृढभूमिः इति। चित्तवृत्ति निरोधोपायान्तरं लक्षितं दृष्टानुश्रविक विषय वितृष्णस्य वशीकारसंज्ञः वैराग्यम् इति। चेतनाचेतनेषु दृष्टविषयेषु आनुश्रविक विषयेषु वितृष्णस्य चित्तस्य अपि च दिव्यादि विषय संप्रयोगेपि चित्तस्य अर्थात् हेयोपादे शून्या या उपेक्षा बुद्धिः भवति सा स्थितिः वैराग्यं कथ्यते। तच्च वशीकरण संज्ञकं भवति। अत्र इदं स्पष्टीकरणीयमस्ति यत् वैतृष्ण्यमात्रमेव वैराग्यस्य लक्षणं नास्ति अपितु सूत्रोक्तं वशीकार संज्ञकं वैतृष्ण्यं वैराग्यस्य निर्भ्रान्तं निरापदं च लक्षणमस्ति। योगराहित्य रूपता एव वितृष्णता नास्ति अपितु भोगप्राप्तिकालेपि अनाभोगात्मिका वृत्तिः वितृष्णा भवति। सा एव वैराग्यपदवाच्या अस्ति। अत्र इदमेव अभिमतम्। आगमेषु वैराग्यस्य यतमान व्यतिरेक इंद्रिय वशीकारेति चतस्रा संज्ञाः उक्ताः। अर्थात् वैराग्यस्य चत्वारः भेदाः सन्ति। चित्तवर्तिनः रागादयः कषायाः सन्ति। तैः इन्द्रियाणि यथास्वं विषयेषु प्रवर्तन्ते। अतः इन्द्रियाणां विषयात् विमुखीकरणाय तथा रागादिमलानां प्रक्षालनाय कृतः यत्नः वैराग्यमस्ति। यतमानसंज्ञकं वैराग्यमस्ति। तदारम्भे सति केचित् कषायाः पक्वाः पच्यन्ते पक्ष्यन्ते च केचित्। तत्र पक्ष्यमानेभ्यः पक्वानां व्यतिरेकेण आवरणं व्यतिरेकसंज्ञकं वैराग्यमस्ति। पूर्वपूर्वाणां चरितार्थत्वात् परस्य चरितार्थता सम्भवा अन्यथा नहि। अतः सूत्रे न ते पृथग्भूताः। तदेवम् अनेन सूत्रेण तन्त्रान्तरसिद्धं वैराग्यचतुष्टयं हेतुमद्भावरूपतः उक्तम्। रागद्वेषशून्या वशीकारसंज्ञा या वितृष्णा सा अपरवैराग्यमस्ति। उत्तरसूत्रे तत्परम् इति वचनात् अस्याः अपरत्वं स्पष्टम्। अपरवैराग्यस्य परं वैराग्यं प्रति कारणत्वमस्ति। अपरवैराग्ययुक्त्या तत्र परं वैराग्यं नाम तत्परं पुरुषख्यातेः गुणवैतृष्ण्यम् इति। इत्युक्तौ दृष्ट अनुश्रविक विषयेषु दोषदर्शी विरक्तः साधकः सत्वपुरुष अन्यताख्यातिकाले पुरुषदर्शनाभ्यासात् तत्पुरुषतत्व शुद्धि विवेक ख्यापितः परं वैराग्यं च विव्रियते। तत्परं पुरुषख्यातेः गुणवैतृष्ण्यम् इति। सा स्थितिः परं वैराग्यम् उच्यते। तच्च ज्ञानप्रसादमात्रं यस्य उदये सति योगी आत्मज्ञानी भवति। एवञ्च मन्यते यत् प्रापणीयं प्राप्तं श्लिष्ट पर्वाभवसंक्रमः छिन्नः यस्य अविच्छेदात् जनित्वा म्रियते मृत्वा च जायते इति। इदमपि स्क्रिप्ट् क्रियताम् अपेक्षितं। ज्ञानस्य पराकाष्ठा एव परं वैराग्यं। तस्य फलं कैवल्यमस्ति। अनेन प्रकारेण अभ्यास वैराग्येति उपायद्वयेन निरुद्ध चित्तवृत्तेः संप्रज्ञाता समाधिः जायते। योगसूत्रे प्रथमपादे उपायसहितः फलसहितश्च योगः समाहितचित्तस्य उत्तमाधिकारिणः कृते प्रोक्तः। तत्र
योगोपायत्वेन अभ्यासवैराग्ये अस्माभिः उक्ते, किन्तु ते अभ्यासवैराग्ये सर्वैः शीघ्रानुष्ठेये न भवतः। अतः विच्युतचित्तः बहिर्मुखोऽपि योगमारुरुक्षुः केनोपायेन योगयुक्तः स्यात् इति जिज्ञासायां तदर्थम् उपायं वक्तुं योगसूत्रे क्रियायोगः निर्दिष्टः। क्रिया एव योगः क्रियायोगः। योगसाधनत्वात् अत्र साध्य साधन अभेदोपचारेण तपादिक्रियाः एव क्रियायोगः इत्युच्यते। तत्र सूत्रमस्ति तपस्वाध्याय ईश्वरप्रणिधानानि क्रियायोगः इति। इदमपि अस्माभिः आदौ उक्तमेव। तत्र आदौ तपः चित्तप्रसादनम् अबाधमानं योगजिज्ञासुभिः आसेव्यम् इति मन्यते। प्रणवादि पवित्राणां जपः मोक्षशास्त्र अध्ययनं वा स्वाध्यायः कथ्यते। इदमपि अस्माभिः पूर्वम् उक्तमेव। अस्य क्रियायोगस्य फलं तु समाधिः। अस्य क्रियायोगस्य फलं समाधिभावना इत्युक्तौ क्रियायोगः समाधिं भावयति, क्लेशांश्च प्रतनूकरोति। उक्तं समाधिभावनार्थः क्लेशतनूकरणार्थश्च इति। क्रियायोगेन प्रतनूकृताः क्लेशाः प्रसङ्ख्यानाग्निना दग्धबीज सदृशाः अप्रथमधर्मिणः क्रियन्ते। यतोहि क्रियायोगस्य प्रतनूकरणमात्रे शक्तिः भवति, न तु क्लेशानां बन्ध्यत्वे तस्य शक्तिर्भवति। क्लेशानां बन्ध्यत्वे इत्युक्तौ अप्रथमधर्मित्वे प्रसङ्ख्यानाग्नेः शक्तिः वर्तते, किन्तु तस्य कृते क्लेशाः प्रविरलीक्रियन्ते। तदनन्तरम् अभ्यासवैराग्याभ्यां क्लेशविरोधिनी सत्त्वपुरुषान्यताख्यातिः उपजायते। तदा सा क्लेशैः अपरामृष्टा भवति। तदा सत्त्वपुरुष अन्यताख्यातिवलिनः दग्धबीजवत् अप्रथमधर्मिणः क्रियन्ते क्लेशाः। एवं क्रियायोगेन कृतं क्लेशतनूकरणं प्रसङ्ख्यानाग्नेः ज्वलने द्वारभूतम् अर्थात् साधनभूतम् अस्ति। तदेवं क्रियायोगस्य ज्ञानादिसाधनतया ज्ञानाद्यङ्गमेव, स तु न साक्षात् मोक्षहेतुः इति योगदर्शनानुसारेण क्रियायोगः अस्माभिः ज्ञातः। योगाङ्गानि यथा योगम् अशुद्धिं शृण्वन्ति, मन्दादिकरणां कृते एतेषां तत्र विधानं वर्तते। इदमपि अस्माभिः आदौ एव चर्चितं वर्तते। तेषु साधनेषु यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः भवन्ति। तत्र कथितेषु अष्टाङ्गयोगेषु अहिंसा सत्यमस्तेयं ब्रह्मचर्यम् अपरिग्रहाः यमाः इति सूत्रेण पञ्चयमाः निर्दिष्टाः सन्ति। तेषु यमेषु प्रथमः यमः अहिंसा। सर्वदा सर्वभूतानाम् अनभिद्रोहः अस्ति अहिंसा। तदुत्तरवर्तिनः यमनियमादयः अहिंसामूलकाः भवन्ति। अहिंसा परिपालनानन्तरं यदि उत्तरवर्तिनः सत्यादयः नानुष्ठीयेरन् तदा असत्यादिभिः अहिंसा मलिना स्यात्। एवं ते सर्वे परस्परं सापेक्षा भवन्ति। द्वितीयः यमः सत्यमस्ति। भाष्यकारेण तल्लक्षणं कृतं सत्यं यथार्थो वाङ्मनसे इति। अर्थात् यथा दृष्टं, यथा अनुमितं, यथा श्रुतं तथा वाङ्मनस्थितिः इति सत्यं कथ्यते। अनन्तरं च अस्तेयमस्ति। स्तेयम् अशास्त्रपूर्वकं परतः द्रव्याणि स्वीकरणं, तत्प्रतिषेधः पुनः अस्पृहारूपम् अस्तेयं भवति। एवमेव गुप्तेन्द्रियस्य उपस्थस्य संयमः ब्रह्मचर्यं कथ्यते। विषयाणाम् अर्जन रक्षण क्षय संगहिंसा दोष दर्शनात् अस्वीकरणम् अपरिग्रहः इति कथ्यते। विषयाणाम् अर्जन रक्षण क्षय संगहिंसा दोष दर्शनात् अस्वीकरणम् अपरिग्रहः इति कथ्यते। नियमाः शौच संतोष तपस्वाध्याय ईश्वर प्रणिधानानि नियमाः उच्यन्ते। तत्र मृज्जलादिभिः खायादि प्रक्षालनं शौचं वर्तते। बाह्यं शौचं भवति इदं। मैत्र्यादिभिः चित्तस्य रागद्वेषादिमलानां प्रक्षालनम् आभ्यन्तरं शौचं कथ्यते। संतोषो नाम तुष्टिः। संतोषस्य चित्तसमाधानार्थत्वात् तस्य योगं प्रति अङ्गत्वं स्वीक्रियते। तपस्तु चान्द्रायणादि भवति अथवा शीतोष्णादि द्वन्द्वसहत्वं वा भवति। यद्यपि चित्तसमाधानं प्रति विप्रकृष्टस्य कायक्लेशादिरूपस्य तपसः योगत्वं न हि दृश्यते, तथापि शरीरादि पोषणाभिरतस्य चित्तस्य कायेन्द्रियमनःखेद परिहारपरायणस्य अत्यन्त शरीरादि आत्मत्वदर्शिनः योगः न सिद्ध्यति। अतः
तपसा उपादानत्वम् अत्र स्वीकरणीयमेव भवति। प्रणवपूर्वाणां च उपनिषत् प्रभृतीनां पवित्राणां जपः स्वाध्यायः कथ्यते। सर्वक्रियाणां तस्मिन् परमगुरौ ईश्वरे फलनिरपेक्षतया समर्पणम् ईश्वरप्रणिधानम् इति उच्यते। समाधिलाभाय साक्षात् परम्परया वा अनेके उपाया वर्णिताः सन्ति। तस्मिन्नेव प्रसङ्गे विलक्षणः सुगमः कश्चन उपायः निर्दिष्टः ईश्वरप्रणिधानाद् वा इति। तत्र ईश्वरस्य प्रणिधानात् समाधिलाभो भवति इत्युक्तम्। कः ईश्वरः तर्हि? क्लेशादि असंस्पृष्टः पुरुषविशेषः ईश्वरः अस्ति। प्रणवः तस्य वाचकोऽस्ति। तत्र भक्तिविशेषः प्रणिधानं भवति। अर्थात् विशिष्य ईश्वरस्य उपासनं प्रणिधानम् इति ज्ञायते। तस्मिन् पुरुषविशेषे विषयसुखादिकं फलमनिच्छन् सर्वासां क्रियाणां समर्पणं प्रणिधानं कथ्यते। तच्च समाधेः तत्फलस्य अवाप्तेः प्रकृष्टः उपायः वर्तते। यमः आसीत् नियमः आसनं। यम नियमानन्तरं योगस्य तृतीय अंगरूपेण आसनमुक्तं। स्थिरसुखमासनम्। आस्यते अनेन आस्ते वा अनेन इति आसनम् इति आसनपदस्य व्युत्पत्तिः वर्तते। अस्य अभिप्रायः वर्तते यत् निश्चलं सुखावहं तद् आसनम् इति। यथा पद्मासनं, वीरासनं, भद्रासनम् इत्यादीनि अनेकानि आसनानि योगशास्त्रे निरूपितानि सन्ति। तत्साधननिर्देशः एवं विहितः वर्तते। प्रयत्न शैथिल्य अनंत समापत्तिभ्याम् इति। अर्थात् शरीरस्य स्वाभाविक प्रयत्नोपरमात् आसनं सिद्ध्यति अथवा नागनायके अनन्ते समापन्नं चित्तम् आसनं निष्पादयति। इदमत्र ध्येयं शरीरधारकः स्वाभाविको प्रयत्नः योगांगस्य आसनस्य कारणं नास्ति, अपितु स्वाभाविक प्रयत्न शैथिल्यम् आसन सिद्धि हेतुः अस्ति। आसन प्रतिष्ठायां सत्यां योगी शीतोष्णादीनि द्वन्द्वैः नाभिभूयते। तत्र सूत्रमस्ति ततो द्वन्द्वानभिघातः इति। अग्रिमः वर्तते प्राणायामः। आसनोत्तरम् इदं योगाङ्गं वर्तते। तस्य प्रतिपादकं सूत्रं वर्तते तस्मिन् सति श्वासप्रश्वासयोः गतिविच्छेदः प्राणायामः इति। अर्थात् सति आसनजये श्वासप्रश्वासयोः गतिविच्छेदः अर्थात् उभयाभावः प्राणायामः कथ्यते। बाह्यस्थवायोः आचमनं श्वासः तथा कौक्षस्य वायोः निस्सारणं प्रश्वासः। प्राणायामस्य सामान्यलक्षणं गतिविच्छेदः। सः शास्त्रोक्तरीत्या स्वाभाविकगतेः प्रतिषेधः इत्यर्थः। स च रेचक पूरक कुम्भकेषु अनुगतः। यद्यपि श्वासप्रश्वासयोः उभयोः गतिविच्छेदः कुम्भके एव भवति, अतः इत्युक्तौ यत्र प्रश्वासपूर्वको गत्याभावः सः बाह्यः रेचकप्राणायामः भवति। यत्र श्वासपूर्वकः गत्याभावः सः आभ्यन्तरः पूरकप्राणायामः भवति। तृतीयः कुम्भकप्राणायामः स्तम्भवृत्तिः यत्र उभयाभावः सकृत्प्रयत्नात् भवति। एते त्रयः प्राणायामाः देश काल संख्याभिः परिमिताः सन्तः दीर्घसूक्ष्म इति ज्ञायन्ते। तत्र सूत्रमस्ति बाह्याभ्यन्तर स्तम्भवृत्तिः देशकालसंख्याभिः परिदृष्टः दीर्घसूक्ष्मः इति। एतदतिरिक्तः चतुर्थः प्राणायामः केवलकुम्भकनाम्ना ज्ञायते। स च रेचक पूरक उभयाक्षेपपूर्वकः गत्यभावः समस्तभूमिजयात् प्राप्तः भवति। सः सकृत्प्रयत्नात् सिद्धो न भवति, अपि तु अभ्यासात् सिद्धो भवति। चित्तस्य स्थिरता इति उक्तमस्माभिः। तर्हि चित्तस्य विक्षेपाः के भवन्ति इति अस्माभिः ज्ञेयं भवति। तत्र चित्तस्य विक्षेपाः योगशास्त्रानुसारेण अन्तरायाः भवन्ति। ते च 9 भवन्ति। व्याधि, स्त्यान, असंशय, प्रमाद, आलस्य, अविरति, भ्रान्तिदर्शन, अलब्धभूमिकत्व, अनवस्थितत्व इति 9 अन्तरायाः भवन्ति। चित्तस्य विक्षेपाः इमे अन्तरायाः चित्तवृत्तिभिः सहैव भवन्ति। तेषाम् अभावे प्रमाणादिचित्तवृत्तयः न भवन्ति। एताः चित्तवृत्तयः एवं अन्तरायाः योगविरोधिनः सन्ति, अतः विक्षेपाः इति उच्यन्ते। एते योगमलाः, योगे प्रतिपक्षाः इत्यपि अभिधीयन्ते। अत्र नवान्तरायाणां किञ्चित् संक्षेपरूपेण अत्र अस्माभिः विवरणं क्रियते। तत्र धातुरस करणवैषम्यं व्याधिः भवति। चित्तस्य अकर्मण्यता स्त्यानं भवति। इदम् एवं स्यात्, एवं न स्यात्,
इति उभयकोटिस्पृक् विज्ञानं संशयः भवति। समाधिसाधनानाम् अभावनं प्रमादः, कायस्य चित्तस्य गुरुत्वात् अप्रवृत्तिः आलस्यं, समाधिभूमेः अलाभः अलब्धभूमिकत्वं, लब्धायां भूमौ चित्तस्य अप्रतिष्ठा अनवस्थितत्वम् इत्यादि भवति। यद्यपि तत्र चित्तम् अवस्थितं भवितव्यम्, एवं संक्षेपेण अन्तरायाः विवृताः सन्ति। एते व्याध्यादयः अन्तरायाः न केवलं योगान्तरायाः अपितु दुःखादिरूपेषु अपि हेतवः भवन्ति। तत्र सूत्रकारः वदति, दुःख दौर्मनस्य अंगमेदयत्व श्वासप्रश्वास अविक्षेपसहभवः। व्याध्यादयः एते न केवलम् अन्तरायाः अपितु दुःखादिरूपेषु एते हेतवः भवन्ति। दुःखं दौर्मनस्यम् अंगमेजयत्वं श्वासः प्रश्वासश्च एते सर्वे विक्षिप्तस्य चित्तस्य भवन्ति, समाहितचित्तस्य एते न भवन्ति। अतएव विक्षेपसहभवः इत्युच्यन्ते। यतोहि व्याध्यादि विक्षेपान्तरमेव जायन्ते, विक्षेपनिवृत्तौ निवर्तन्ते। अत्र दुःखादीनि क्रमेण व्याख्यातव्यानि सन्ति। प्रतिकूलवेदनीयं दुःखम् आध्यात्मिकं शारीरं मानसं च द्विधं, तच्च व्याधिवशात् कामादिवशाच्च जायते। आदिभौतिकं व्याघ्रादिजनितं भवति, आदिदैविकं च ग्रहपीडादिजनितं भवति। तच्च इदं त्रिविधं दुःखं प्राणिमात्रस्य प्रतिकूलवेदनीयतया हेयमस्ति। इच्छाविघातात् चेतसः क्षोभः दौर्मनस्यमित्युच्यते। यदङ्गानि एजयति कम्पयति तदङ्गमेजयत्वम् उच्यते। अनिच्छतः प्राणः यद् बाह्यं वायुम् आचामति सः श्वासः समाध्यङ्गे रेचकविरोधी भवति। अनिच्छतोऽपि प्राणः यत् कौक्ष्यं वायुं निस्सारयति सः प्रश्वासः समाध्यङ्गपूरकविरोधी भवति। एते विक्षेपाः समाधिप्रतिपक्षाः सन्ति, अतः अभ्यासवैराग्याभ्यां निरोद्धव्याः सन्ति। तथापि तत्प्रतिषेधार्थम् एकतत्वाभ्यासः इति उक्तमस्ति। अर्थात् विक्षेपप्रतिषेधार्थम् एकतत्वालम्बनं चित्तमभ्यसेत्। तच्च एकं तत्त्वम् ईश्वरः वर्तते। विवादविषयः तथापि प्रकृतत्वात् एकतत्त्वेन ईश्वरस्य बोधो भवति। अतः एकतत्वाभ्यासेन अर्थात् ईश्वरप्रणिधानेन प्रत्यक्चेतनाधिगमः भवति, अन्तरायाः नष्टा भवन्ति इति शास्त्रस्य सरणिः। एवं योगशास्त्रे बहवः विषयाः तत्र तत्र अस्माभिः चर्च्यन्ते। बहु विस्तृतोऽयं शास्त्रविशेषः। सर्वोऽपि अस्य शास्त्रस्य विषयः अत्र विस्तरेण चर्चितुं न शक्यते। तथापि अस्माभिः किञ्चित् यथाशक्ति विषयाः चर्च्यन्ते। योगदर्शनस्य प्रमुखोऽयं विषयः वर्तते समाधिः, यः चित्तस्य एकाग्रतारूपः परिणामः। स एव योगः इत्याख्यायते। एकाग्रे चित्ते बहिर्वृत्तिनिरोधः तथा निरुद्धे चित्ते सर्वासां वृत्तीनां संस्काराणां च प्रविलयः भवति। अतः एकाग्रनिरुद्धयोः भूम्योः समाधेः आविर्भावः जायते। स च समाधिः द्विविधः, सम्प्रज्ञातः असम्प्रज्ञातश्च। सम्यक् ज्ञायते साक्षात् क्रियते ध्येयं यस्मिन् सः सम्प्रज्ञातः। अर्थात् यत्र भावस्य स्वरूपं संशय विपर्ययरहितत्वेन प्रकर्षेण च ज्ञायते सः सम्प्रज्ञातसमाधिः कथ्यते। ध्येयातिरिक्त सकलवृत्तिनिरोधः सम्प्रज्ञातसमाधौ भवति। सः सबीजसमाधिः अस्ति। सः चतुर्विधः भवति: सवितर्कः, सविचारः, सानन्दः, सास्मितः इति। वस्तुतः सम्प्रज्ञातसमाधौ इमाः चतस्रः अवस्थाः भवन्ति। अत्र सम्प्रज्ञातस्वरूपभेदाः इदानीम् उक्ताः। इदमत्र ध्येयं विषयान्तरपरिहारेण चेतसि भाव्यस्य पुनः पुनः निवेशनं भावना अस्ति। तत्र यदा पूर्वापरानुसन्धानेन शब्दार्थोल्लेखसम्भेदेन च महाभूतेन्द्रियाणि स्थूलानि विषयरूपेण गृहीत्वा भावना प्रवर्तते, यदा अस्मिन्नेव आलम्बने अनुसन्धानोल्लेखं विना भावना प्रवर्तते तदा निर्वितर्कः समाधिः जायते। यदा सूक्ष्मविषयम् आलम्ब्य तस्य देशकाल धर्मावच्छेदेन भावना प्रवर्तते तदा सविचारः। अस्मिन्नालम्बने धर्माच्छेदं विना धर्मिमात्रावभासितत्वेन क्रियमाणा भावना निर्विचारसमाधिः कथ्यते। यदा रजस्तमो लेशानुविद्धम् अंतःकरणसत्त्वं भवति तदा चित्तशक्ते गुणभावात् भाव्यमानस्य सुखप्रकाशमय सत्त्वस्य उद्रेकात् सानन्दसमाधिः भवति। अत्र धीराः जनाः प्रधानपुरुषरूपं तत्त्वान्तरं न पश्यन्ति,
ते देह अहंकार शून्यत्वात् विदेहाः कथ्यन्ते। इयं ग्रहण समापत्तिः अस्ति। ततः परं रजस्तमोलेशात् अनविभूतं शुद्धं सत्त्वम् आलम्बनीकृत्य या भावना प्रवर्तते तस्या चिच्छक्तेः उद्रेकात् ग्राह्यस्य सत्त्वस्य न्यग्भावादपि सत्तामात्रा च शेषत्वेन यः समाधिः ज्ञायते सः सास्मितः इत्युच्यते। अत्र सन्तुष्टा जनाः परमात्मानं पुरुषं न पश्यन्ति, तेषां चेतसि स्वकारणे लये ते प्रकृतिलयाः कथ्यन्ते। अपि च ये योगिनः परं पुरुषं ज्ञात्वा तस्यैव भावनायां प्रवर्तन्ते तेषां या विवेकख्यातिः जायते सा गृहीतसमापत्तिः उच्यते। एवञ्च अस्माभिः अस्मिन् पाठे योगदर्शनम् अवलम्ब्य संक्षेपेण चर्चा कृता वर्तते। यथा अत्र अस्माभिः पूर्वमेव उक्तं सर्वोऽपि योगदर्शनाश्रितः विषयः एकस्मिन् पाठे चर्चितुं न शक्यः, तथापि स्थालीपुलाकन्यायेन केचन अंशाः अत्र अस्माभिः संक्षेपेण निरूपिताः सन्ति। योगदर्शनस्य तत्र प्रवर्तकाः आचार्याः पतञ्जलि महर्षयः भवन्ति। योगदर्शनमिति यदस्माभिः अद्य पठितं तद् वस्तुतः राजयोगः भवति। हठयोगस्तु अन्यत्र हठयोगप्रदीपिका, घेरण्यसंहिता इत्यादिषु ग्रन्थेषु द्रष्टव्यं भवति। अतः अस्मिन् पाठे अस्माभिः राजयोगम् अवलम्ब्य कश्चन चर्चाविशेषः प्रस्तुतः। प्रायः सर्वैः ज्ञातमिति मन्ये। वस्तुतस्तु योगदर्शनस्य बालप्रिया हिन्दीटीकायां श्रुतिप्रमाणेन निरूपितं यत् प्रतिप्रसवः कैवल्यमित्यनेन महर्षिः पतञ्जलिः प्रपञ्च उपरमात्मिका मुक्तिं लक्षयति, स यो हवै तत्परमं ब्रह्मवेद ब्रह्मैव भवति इति। तत्र श्रीकृष्णवल्लभाचार्यैः भाष्ये प्रतिपादयन्ति आत्यन्तिकदुःखत्रय अत्यन्ताभावरूपं कैवल्यं तु केवल स्वात्मरूपमात्र अनुभवरूपमिति। अतस्ततोपि अधिकं परमेश्वरोपासनया भगवच्छरणे निवासरूपं कैवल्यं परमामुक्तिः इत्युच्यते। स्वामिनारायणभाष्ये भक्तिपरकं विवेचनं कृतं वर्तते। एवं योगदर्शनस्य भिन्नभिन्नाः टीकाः मोक्षम् अन्यथा अन्यथा इतोपि विस्तृतरूपेण व्याख्यां कुर्वन्ति। ताः सर्वाः टीकाः अध्येयाः छात्रैः। एवं योगदर्शनं सूत्रं पातञ्जलसूत्रं तद्भाष्यं टीकाः सर्वैः अध्येयाः इत्युक्त्वा विरम्यते। धन्यवादः।